श्रीमात्रे नमः। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्थं शम्भोरपरपमपि सङ्केतितमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुजाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धात हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरि सस्थिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः स्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः। श्रीमात्रे नमः।